ी प्राणनायका शिव स्वागतं प्रियपरिपालका कल्याणं वैभोगम् आनादरादा न शुभयोगम् कल्याणौ वैभोगम् आनादरागानशुभयोग अगजानन पद्मार्कं गजा नन महर्निशम् अनेकदं तं भक्तानाम् एकदं अयं मुहूर्तः सुमुहूर्तोऽस्तु एतत् सुमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्त आनुकूल्यता फलसिद्धिरस्तु आचम्या स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः धोक्षजाय नमः नाथसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः प्राणायामे विनियोगः अङ्गुल्याग्रे नासिकाग्रे सम्पीड्यं पापनाशनं प्राणायाममिदं प्रोक्तं वृषभिः परिकल्पितम् ओमापो ज्योतीरसोऽमृतं ब्रह्मभूर्भुवस्वरोम् अद्य पूर्वोच्चरित एवङ्गुणविशेषणविशिष्टाजां शुभदितौ श्रीमदखिलाण्डकोडिब्रह्माण्डनायकस्य देवदेवात्मकस्य सार्वभौमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थम् अवतीर्णस्य श्रीसीतारामचन्द्रस्वामिनः सम्पूर्ण अनुग्रहप्रसादेन आ चन्द्रार्कम् अनेकवैशेषिकसुखानुभवसौभाग्यपरम्पराभिवृद्धिद्वारा जन्मदिनोत्सवाख्ये शुभकर्मणि श्रीसीतारामकल्याणमहोत्सवाख्यङ्करमकरिष्ये गङ्गे च यमुने चैव गोदावरीसरस्वती नर्मदे सिन्धुकावेर्यौ जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याताः चन्द्रभागाः प्रकीर्तिताः गणानां न्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रन्वन्नुतिभिस्सीदसादनं श्रीमन्महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि लं पृथ्वीतत्त्वात्मने नमः गन्धं समर्पयामि अहम् आकाशतत्त्वात्मने नमः पुष्पं परिकल्पयामि यं वायुतत्त्वात्मने नमः धूपं परिकल्पयामि रं वह्नितत्त्वात्मने नमः दीपं परिकल्पयामि त्वम् अमृततत्त्वात्मने नमः अमृतोपहारनिवेदनं परिकल्पयामि सं सर्वतत्त्वात्मने नमः ताम्बूलादिसकलोपचारपूजां परिकल्पयामि प्रत्यागतमिमं वरं विष्णुरूपिणम् इक्ष्वाकुलवंशोद्भवं वासिष्ठसगोत्रम् श्रीरामचन्द्रवर्माणम् इमं वरं मधुपर्केण पूजयिष्ये श्रीसीतारामचन्द्रपरब्रह्मणे नमः आवाहनं समर्पयामि ध्यानम् श्रीभद्राचलदिव्यभव्यशिखरः प्रोत्तुङ्गसौधान्तरे नित्यश्रीमतिसुन्दरे मणिमये सिंहासने भासुरे శ్వాసీన సహ సీతయా వామా విశ్రాంత శ్రీరామ పరిపూర్ణ శాశ్వత కురీమ దంపతీ శ్రీసీతారామచంద్రఫలబ్రహ్మణే నమ ఆవాహనం సమర్పయా మాట ఒకే బాణం రాముడు ఒకే మన తమాసీ సుమండి మంత్రం చదువు రాముని తా సరిగా సీత దుఃఖా శ్రీమల్లి కలుగా తల తల పారలు కలం లాలుగా చిన్న శివధనుస్సులో కళకళలన్నీ గట్టిగా నరసురకి నరకింపురుషాదుల కల కళలన్నీ కరదేలన్నీ మరిపత్రైదు హరికి జరిగిన పెళ్ళికి బట్టగిలి గడు బాగాలు దూతగా చేసిన ప్రేమల కథానాయకుడు విలుపునంతి సీతమ్మ పక్కన మేఘముగా నిలిచినంతనే ਡਿੱਕਿੱਟ ਤਲਮ జానకి పటికాగల నని ఆనాడు ఆనాడు ఎవరు అనుకోనిది ఈనాడు మనకు నిజమైనది ఆ రామాయణ మన జీవన పారాయణ रामचन्द्राय जनकराजजा मनोहराय मामता विष्टदाय मयितमङ्गलम् रामचन्द्राय जनकराज या मनोहराय मामता विष्टदाय मलितमङ्गलम्